ओंकारं ममलेश्वरं परल्यं वैद्यनाथं च डाकिन्यं भीमशङ्करं सेतुबन्धेतु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशम् उष्णेशं च शिवालये वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमी तटे हिमालये तु केदारम् उष्णेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठे नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति सप्तजन्मकृतं पापं स्मरणेन विनश्यति। ओम भूर्भुवस्वः भगवते सांब सदाशिवाय नमः। आंख बंद करके भगवान शिव का मान